ஸ்ரீ குருபியோ நமக. ஸ்ரீ கணேஷாய நமக. ஸ்ரீ மகாகணபதி சகஸ்ரநாம ஸ்தோத்திரம். ஸ்ரீமத் கணேஷ திவ்ய சகஸ்ரநாம ஸ்தோத்திரம். ஓம் गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंश्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो बीरुर्मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो गणाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गृणिः कविः कवीनां ऋषभो ब्रह्मणां ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेकली दुर्निमित्तहृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्रादिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो बालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवस्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्सृतिः ब्रह्माण्डकुम्भश्चिद्व्योम बालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मा धर्मोष्टः सामबृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः भ्रूमध्य संस्थितकरो ब्रह्मविद्यामदोदकः व्योमनाभिश्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुर्धस्रजानुकः पातालजङ्गो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः कृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगलः पूजावारिनिवारितः प्रतापी काश्यपसुतो गणपोविष्टपी बली यशस्वी धार्मिकस्वोजः प्रथमः प्रमतेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः
सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वर्णिदामत्रयालयः उन्नतप्रपदो गूढकुल्पः संवृतपाष्णिकः पीनजङ्गश्लिष्टजानुस्थूलोरुःप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्टो लम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्टपल्लवः श्वेतश्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताली समुद्गकः मातुलुङ्गधरश्च्यूतकलिकाभृतकुटारवान् पुष्करस्तस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोद जननः सप्रमोद प्रमोदनः समेदित समृद्धि श्रीऋद्धि सिद्धिप्रवर्तकः दत्त सौमुख्य सुमुखः कान्तिकन्दलिताशयः मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्य दुर्मुखः विघ्नसम्पल्लवोपघ्नः सेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्र श्रीरधिष्ठितवसुन्धरः वसुन्धरा मदोन्नद्द महाशङ्खनिधि प्रभुः नमद्वसुमती मौली महापद्मनिधि प्रभुः सर्वसद्गुरु संसेव्य शोचिष्केश हृदाश्रयः ईशानमूर्धा देवेन्द्र शिखः पवननन्दनः अग्रप्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित् ऐरावतादि सर्वाशा वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजितार्चितपादाब्जो नित्यावदंसितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्त सुखद सुमङ्गल सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी कामनः कामिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दन श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो कुम्भीजस्तुङ्गशक्तिकः विश्वादिजननत्राण स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदगूर्णितलोचनः उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः
अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरतो ह्यच्युतोऽमृतमक्षरम् अप्रतर्क्योऽक्षयो जय्यो नादारो नामयो मलः अमोघसिद्धिरद्वैतमघोरो प्रमिताननः अनाकारोऽब्धिभूम्यग्निबलग्नो व्यक्तलक्षणः आधारपीठ आधार आधारादेयवर्जितः आखुकेतन आशापूरक आखुमहारथः इक्षुसागर मध्यस्थ इक्षुभक्षण लालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इद्मप्रिय इडाभाग इडादामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत ईतिका ईशनात्रयकल्पान्त ईहा मात्रविवर्जितः उपेन्द्र उडुबृन्मौलिरुण्डेरकबलिप्रियः उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः ऊर्जस्वाणूष्मलमद ऊहापोहदुरासदः ऋग्यजुस्साम सम्भूतिर्रिद्धिसिद्धिप्रदायकः ऋजुचित्तैकसुलभ ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः येजिताखिलदैत्यश्रीरेदिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावतनिबाननः ओंकारवाच्य ओंकार ओजस्वाणोषधीपतिः औदार्यनिधिरौदत्य दुर्य औन्नत्यनिस्वनः अङ्कुशस्सुरनागानाम् अङ्कुशस्सुरविद्विषाम् अस्समस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुदरः कल्पः कपर्दीकलबाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कतकः कटिसूत्रभृत् कर्वखड्गप्रियः खड्गः कान्तान्तस्थः कनिर्मलः कल्वाटशृङ्गनिलयः कट्वाङ्गी कदुरासदः गुणाढ्योगखनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरोर्गुरुः घण्टा गर्गरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरः सुकृच्छण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्ता मणिश्चर्वाणलालसः छन्दश्चन्दो वपुश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः जलज्जलोल्लसद्दान जङ्कारिभ्रमराकुलः टङ्कारस्पारसम्रावष्टङ्कारिमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डोडाकिनीशोडामरोडिण्डिमप्रियः डक्काणिनादमुदितो डौको डुण्डिविनायकः तत्त्वानां परमं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्ताणुप्रियस्ताता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमतनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणधारणः दंश्रालग्नद्विपघटो देवार्तनृगजागृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः
प्रमाणप्रत्ययातीतः प्रणतातिनिवारणः फलहस्तपणिपतिः पेत्कारः पाणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः ब्रह्मनादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः भ्रुक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्य गोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विश्वबन्धन विष्कम्बाधारो विश्वेश्वरप्रभुः शब्दब्रह्मशमप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शिखरीश्वरः षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषज भेषजं सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सदसद्व्यक्तिदायकः साक्षी समुद्रमतनः स्वयं वेद्य स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यबुक् हव्यो हुतप्रियो हर्षो हृल्लेखामन्त्रमध्यगः क्षेत्रादिपक्षमाभर्ता क्षमा परपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकारकः लवस्तुष्टिः कलाकाष्ठा निमेषस्तत्परः क्षणः घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशं पक्षो मासोयनं वर्षं युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारः करणमंशकं लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जयत् भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः त्रिदशः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्याः पशवः खगाः समुद्रा सरितः शैलः भूतं भव्यं भवोद्भवः सांख्यं पातञ्जलं योगः पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौषड्वौषड्वषण्णमः ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः एक एकाक्षराधारः एकाक्षरपरायणः एकाग्रधीरेकवीरः एकानेकस्वरूपदृक् द्विरूपो द्विभुजोऽध्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः
त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडद्वद्वान्तविद्वांसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षट्वैरिवर्गविद्वांसी षडूर्मिभयभञ्जनः षट्तर्कदूरः षट्कर्मनिरतः षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्दिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दो मकप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धः श्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यकविप्रियः नवनागासनाद्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिभिरुद्रैस्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डो द्वादशान्तनिकेतनः त्रयोदशाभिधा भिन्न विश्वे देवादिदैवतं चतुर्दशेन्द्रवरदश्चतुर्दश मनुप्रभुः चतुर्दशाद्य विद्याढ्यश्चतुर्दश जगत्प्रभुः साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः षोडशाधारनिलय षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधी सृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमाणेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवादीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलात्मकः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी बृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीकः शतमकः शतधारावरायुधः
सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्षबलापकः दशसाहस्रपणभृत्पणिराजकृतासनः अष्टाशीतिसहस्राद्यमकर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियादारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रत्येकाशः कोटिचन्द्रांशुनिर्मलः शिवाभवाद्यष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्तं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संयमनं विश्वसंवादो वेदपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्यादिवृद्धिश्च सकृदस्य जपाद् भवेत् वश्यं चतुर्विधं नृणां जपादस्य प्रजायते।